Chapter 11, Shloka 9. Sanjaya उवाच। सञ्जय उवाच। सञ्जय उवाच। एवमुक्त्वा ततो राजन्। एवमुक्त्वा ततो राजन्। एवमुक्त्वा ततो राजन्। महायोगेश्वरो हरिः। महायोगेश्वरो हरिः। महायोगेश्वरो हरिः। सञ्जय उवाच। एवमुक्त्वा ततो राजन् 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 महायोगेश्वरो हरिः। दर्शयामास पार्थाय। दर्शयामास पार्थाय। दर्शयामास पार्थाय। परमं रूपमैश्वरम्। परमं रूपमैश्वरम्। परमं रूपमैश्वरम्। दर्शयामास पार्थाय। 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 परमं रूपमैश्वरम्। सञ्जय उवाच। एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः। दर्शयामास पार्थाय परमं रूपमैश्वरम्। Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.